जामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् रुच्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सुयभूषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टिः सुधन्मायो विश्वस्य क्षेदिवेशजस्य यक्ष्वा महेशो मनसाय रुद्रं नमोभिर्देवमसुरन्धुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभे शशोयं शिवाभिमृच्छवे स्वाहा ओम नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो ओम हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय च अर्णाय च नमः शिंगाय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रेवदाय च दूरेवदाय च नमः तन्त्रे च हनियसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवधराय च नमः तीर्थ्याय च गोल्याय च नमः पार्याय च मार्याय च नमः रतरणाय च तरुणाय च नमः आधार्याय च दाध्याय च नमः शिष्टाय च भेन्याय च नमः सिकच्चाय च प्रमाह्याय च नमः इरिण्याय च प्रपद्याय च नमः विभुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमः गोष्ठाय च गृह्याय च नमः तल्प्याय च गेह्याय च नमः काट्याय च गर्भरेष्ठाय च नमः हृदयाय च निवेष्टाय च नमः पागुं सभ्याय च रजस्याय च नमः शुष्काय च हरित्याय च नमः लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पन्याय च वर्धसिद्ध्याय च नमः गुणमाणाय च विज्ञते च नमः आख्यते च प्रज्ञते च नमः वक्तिरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमः विजिन्वत्केभ्यो नमः आणिर्हतेभ्यो नमः आमीवत्केभ्यः शरणं शरणं शरणमय्यप्पा
స్వామి శరణమయ్యప్ప స్వామి శరణమయ్యప్ప అపరాధ రక్షకనే శరణమయ్యప్ప ఓం హిరణ్యవర్ణాం హరిణీం సువర్ణరజతస్రజాం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మహావహ తాం మహావహ జాతవేదో లక్ష్మీమణపగామినీం యస్యాం హిరణ్యం విందేయంగామశ్వం పురుషాణం అశ్వపూర్వాం రథమధ్యామస్తినాద ప్రబోధినీం శ్రియం దేవీముపక్వయే శ్రీర్మా దేవీ జిషదాం కాంసాస్మితాం హిరణ్యప్రాకారామార్ధ్రాంజలంతేం తృప్తాం దర్పయంతీం పద్మే స్థితాం పద్మవర్ణాం దామిహోపక్వయే శ్రియం చంద్రాం ప్రభాసాం యశసా జ్వలంతీం శ్రియం లోకే దేవజుష్టాముదారాం तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां तां वृणे आदित्यवर्णे तपसो दिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च माह्या अलक्ष्मी उपैतु मां देवसगः कीर्तिश्च परिणाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिव समृद्धिं च सर्वानिर्नुद मे गृहात् वन्दद्भारान्दुराददिशानित्यपुष्टां गरीशिनीम् ईश्वरीकं सर्वभूतानां दामिहोपह्वये श्रियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममाभूतिं वाजसत्यमशीमहि पशूनागं रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भवगर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्पृशन्तु सिग्धानि जिग्लीदवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यक्कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमणवगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान्विन्देयं पुरुषाणं यशुचिप्रयतो भूत्वा जुह्यादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् आनन्दकर्तमश्चैव जिग्लीत इति विश्रुताः ऋषयस्ते त्रयपुत्रा स्वयं श्रीदेवी देवता पद्मादने पद्मवोरो पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन लभाम्यहम् अश्वदायी च गोदायी धनदायी महाधने धनं मे जुषदां देवी सर्वकामार्थसिद्ध ஒரு முனதாகி குருவினவே
கருணை நீர்க்கும் எவனையும் வெல்லும் திருவடியை காண வந்தோ பள்ளிக்கட்டு சபரிமலை